श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे एकविंशत्युत्तरशततमः सर्गः। रामेण सीतास्वीकारः। एतच्छ्रुत्वा शुभं वाक्यं पितामहसमीरितम् अङ्केनादाय वैदेहीम् उत्पपात विभावसुः। सविधूय चितां तां तु वैदेहीं हव्यवाहनः उत्तस्थौ मूर्तिमानाशो गृहीत्वा जनकात्मजाम्। तरुणादित्यसङ्काशां तप्तकाञ्चनभूषणां रक्ताम्बरधरां बालां नीलकुञ्चितमूर्धजाम्। अक्लिष्टमाल्याभरणां तथा रूपां मनस्विनीं ददौ रामाय वैदेहीम् अङ्के कृत्वा विभावसुः। अब्रवीच्च तदा रामं साक्षी लोकस्य पावकः एषा ते रामवैदेही पापमस्यां न विद्यते। नैव वाचा न मनसा नानुध्यानान्न चक्षुषा सुवृत्ता वृत्तशौण्डेरा न त्वाम् अतिचचारः। रावणेनापनीतैषा वीर्योत्सिक्तेन रक्षसा त्वया विरहिता दीना विवशा निर्जनाद्वनात्। रुद्धा चान्तःपुरे गुप्ता त्वच्चित्ता त्वत्परायणा रक्षिता राक्षसी संघैः विकृतैर्घोरदर्शनैः। प्रलोभ्यमाना विविधं भर्त्स्यमाना च मैथिली नाचिन्तयत तद्रक्षः त्वद्गतेनान्तरात्मना। विशुद्धभावां निष्पापां प्रतिगृह्णीष्व राघव न किञ्चिदभिधातव्यम् अहमाज्ञापयामि ते। ततः प्रीतमना रामः श्रुत्वैतद्वदतां वरः दध्यौ मुहूर्तं धर्मात्मा बाष्पव्याकुललोचनः। एवम् उक्तो महातेजाः द्युतिमान् दृढविक्रमः अब्रवीत् त्रिदशश्रेष्ठं रामो धर्मभृतां वरः। अवश्यं त्रिषु लोकेषु न सीता पापमर्हति दीर्घकालोषिता हीयं रावणान्तःपुरे शुभा। बालिशः खलु कामात्मा रामो दशरथात्मजः इति वक्ष्यन्ति मां सन्तः जानकीम् अविशोध्य हि। अनन्यहृदयां भक्तां मच्चित्तपरिवर्तिनीम् अहमप्यवगच्छामि मैथिलीं जनकात्मजाम्। प्रत्ययार्थं तु लोकानां त्रयाणां सत्यसंश्रयः उपेक्षे चापि वैदेहीं प्रविशन्तीं हुताशनम्। इमामपि विशालाक्षीं रक्षितां स्वेन तेजसा रावणो नातिवर्तेत
वेलामिव महोदधिः न हि शक्तः स दुष्टात्मा मनसापि हि मैथिलीं प्रदर्शयितुमप्राप्तां दीप्ताम् अग्निशिखामिव नेयमर्हति चैश्वर्यं रावणान्तःपुरे शुभा अनन्या हि मया सीता भास्करेण प्रभा यथा विशुद्धा त्रिषु लोकेषु मैथिली जनकात्मजा न हि हातुम् इयं शक्या कीर्तिरात्मवता यथा अवस्यन्तु मया कार्यं सर्वेषां वो वचः शुभं स्निग्धानां लोकमान्यानां एवं च ब्रुवतां हितम् इतीदमुक्त्वा विदितं महाबलैः प्रशस्यमानः स्वकृतेन कर्मणा समेत्य रामः प्रियया महाबलः सुखं सुखार्होऽनुबभूव राघवः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 1विंशत्युत्तरशततमः सर्गः।